ॐ श्रीगुरुभ्यो नमः। हरिः ओम्। ॐ वषट्ते देव षड्वषट्ते ते विष्णो विष्णो दे दे विष्णो विष्णवासः सो विष्णो विष्णवासः विष्णो इति विष्णो आस आकृणोमि कृणोम्यास आस आकृणोमि आकृणोमि कृणोमि तत्तत् कृणोमि कृणोमि तत् तन्मे मे तत्तन्मे मे जुषस्व जुषस्व मे जुषस्व जुषस्व शिपिविष्ट शिपिविष्ट जुषस्व जुषस्व शिपिविष्ट शिपिविष्ट हव्यं हव्यं शिपिविष्ट शिपिविष्ट हव्यं शिपिविष्टेति शिपिविष्ट हव्यमिति हव्यं वर्धन् दत्त्वा त्वा वर्धन् वर्धन् दत्त्वा त्वा सुष्ठुदयः सुस्तुदयस्त्वा त्वा सुष्ठुदयाः सुष्ठुदयो गिरो गिरः सुस्तुदयः सुष्ठुदयो गिराः सुस्तुदय इति सुस्तुदयाः गिरो मे गिरो गिरो मे यूयं यूयं मे यूयं यूयं पाद पाद यूयं यूयं पाद पाद स्वस्तिभिः स्वस्तिभिः पाद पाद स्वस्तिभिः स्वस्तिभिः सदा सदा स्वस्तिभिः स्वस्तिभिः सदा स्वस्तिभिरिति स्वस्तिभिः सदा नो नः सदा सदा नः न इति नः वषट्ते विष्टवासः कृणोमि तन्मे जुषस्व शिपिविष्ट हव्यम् वर्धन् दत्त्वा सुष्ठुदयो गिरो मे यूयं पात स्वस्तिभिः सदा नः। ॐ वषट्ते देव षड्वषट्ते ते विष्णो विष्णो दे दे विष्णो विष्णवासः सो विष्णो विष्णवासः विष्णो इति विष्णो आस आकृणोमि कृणोम्यास आस आकृणोमि आकृणोमि कृणोमि तत्तत् कृणोमि कृणोमि तत् तन्मे मे तत्तन्मे मे जुषस्व जुषस्व मे जुषस्व जुषस्व शिपिविष्ट शिपिविष्ट जुषस्व जुषस्व शिपिविष्ट शिपिविष्ट हव्यं हव्यं शिपिविष्ट शिपिविष्ट हव्यं शिपिविष्टेति शिपिविष्ट हव्यमिति हव्यं वर्धन् दत्त्वा त्वा वर्धन् वर्धन् दत्त्वा त्वा सुष्ठुदयः सुस्तुदयस्त्वा त्वा सुष्ठुदयाः सुष्ठुदयो गिरो गिरः सुस्तुदयः सुष्ठुदयो गिराः सुस्तुदय इति सुस्तुदयाः गिरो मे गिरो गिरो मे यूयं यूयं मे यूयं यूयं पाद पाद यूयं यूयं पाद पाद स्वस्तिभिः स्वस्तिभिः पाद पाद स्वस्तिभिः स्वस्तिभिः सदा सदा स्वस्तिभिः स्वस्तिभिः सदा स्वस्तिभिरिति स्वस्तिभिः सदा नो नः सदा सदा नः न इति नः वषट्ते विष्टवासः कृणोमि तन्मे जुषस्व शिपिविष्ट हव्यम् वर्धन् दत्त्वा सुष्ठुदयो गिरो मे यूयं पात स्वस्तिभिः सदा नः। हरिः ओम्।